श्रीपञ्चमुखी हनुमत्कवचम्। अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य ब्रह्मा ऋषिः, गायत्री छन्दः, श्रीहनुमान् देवता, राम बीजं, मम शक्तिः, चन्द्रः कीलकम्। ॐ रौं कवचाय हुं, रौं अस्त्राय फट्, ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहरणाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्रीपञ्चमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीरामचन्द्रो देवता, सीता इति बीजं, हनुमानीति शक्तिः, हनुमत्प्रीत्यर्थे पाठे विनियोगः। ध्यानम्। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनायामृतविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं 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 हं छं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय। नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेत पिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षग्रह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रु निवारण। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धन। त्रिवारं पठते नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्कर। पञ्चवारं पठे नित्यं सर्वरोगनिवारण। षड्वारं तु पठे नित्यं सर्वदेववशीकरं। सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकम्। नववारं पठे नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। कपिश्रेष्ठाय शूराय सुग्रीवप्रियमन्त्रिणे जानकीशोकनाशाय आञ्जनेयाय मङ्गलम्। मनोवेगाय उग्राय कालनेमि विदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम्। महाबलाय शान्ताय दुर्दण्डे बन्धमोचन मैरावणविनाशाय आञ्जनेयाय मङ्गलम्। पर्वतायुधहस्ताय राक्षः कुलविनाशिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम्। विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिः सेवितायास्तु आञ्जनेयाय मङ्गलम्। दीर्घबालाय कालाय लङ्कापुरविदारिणे लङ्किणीदर्पनाशाय आञ्जनेयाय मङ्गलम्। नमस्तेऽस्तु ब्रह्मचारिन् नमस्ते वायुनन्दन नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम्। प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम्। आञ्जनेयाष्टकमिदं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशनम्। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। स्य श्रीपञ्चमुखे हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः। अनुष्टुप् छन्दः। श्रीरामचन्द्रो देवता। सीता इति बीजम्। हनुमानीति शक्तिः। हनुमत्प्रीत्यर्थे पाठे विनियोगः। ध्यानम्। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहम्। श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनायामृतविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं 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 हं छं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेत पिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारण। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं पठते नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं। पञ्चवारं पठे नित्यं सर्वरोगनिवारणं। षड्वारं तु पठे नित्यं सर्वदेववशीकरम्। सप्तवारं पठेन्नित्यं सर्वकामार्थसिद्धिदाम्। अष्टवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। नववारं पठेन्नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदाम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। कपिश्रेष्ठाय सूराय सुग्रीवप्रियमन्त्रिणे जानकी शोकनाशाय आञ्जनेयाय मङ्गलम्। मनोवेगाय उग्राय कालनेमि विदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम्। महाबलाय शान्ताय दुर्दण्डे बन्धमोचन मैरावणविनाशाय आञ्जनेयाय मङ्गलम्। पर्वतायुधहस्ताय राक्षः कुलविनाशिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम्। विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिः सेवितायास्तु आञ्जनेयाय मङ्गलम्। दीर्घबालाय कालाय लङ्कापुरविदारिणे लङ्किणीदर्पनाशाय आञ्जनेयाय मङ्गलम्। नमस्तेऽस्तु ब्रह्मचारिन् नमस्ते वायुनन्दन नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम्। प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम्। आञ्जनेयाष्टकमिदं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशनम्। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। स्य श्री पञ्चमुखे हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीरामचन्द्रो देवता, सीता इति बीजं, हनुमानीति शक्तिः, हनुमत्प्रीत्यर्थे पाठे विनियोगः। ध्यानं वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अंगद लक्ष्मण महाकपिसैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचंद्रवर प्रसादाय षट्प्रयोगागम पंचमुखी हनुमन् मंत्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते परयंत्र तंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं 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 हं छं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष ग्रह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रुसंहारणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रु निवारण। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धन। त्रिवारं पठते नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं। पञ्चवारं पठे नित्यं सर्वरोगनिवारणं। षड्वारं तु पठे नित्यं सर्वदेववशीकरं। सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकम्। नववारं पठे नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदाम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। कपिश्रेष्ठाय सूराय सुग्रीवप्रियमन्त्रिणे जानकीशोकनाशाय आञ्जनेयाय मङ्गलम्। मनोवेगाय उग्राय कालनेमि विदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम्। महाबलाय शान्ताय दुर्दण्डे बन्धमोचन मैरावणविनाशाय आञ्जनेयाय मङ्गलम्। पर्वतायुधहस्ताय राक्षः कुलविनाशिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम्। विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिः सेवितायास्तु आञ्जनेयाय मङ्गलम्। दीर्घबालाय कालाय लङ्कापुरविदारिणे लङ्किणीदर्पनाशाय आञ्जनेयाय मङ्गलम्। नमस्तेऽस्तु ब्रह्मचारिन् नमस्ते वायुनन्दन नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम्। प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम्। आञ्जनेयाष्टकमिदं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशन। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। स्य श्री पञ्चमुखे हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीरामचन्द्रो देवता सीता इति बीजम् हनुमानीति शक्तिः हनुमत्प्रीत्यर्थे पाठे विनियोगः। ध्यानम् वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशादृंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनायामृतविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं। शं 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 हं छं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूतप्रेत पिशाच ब्रह्मराक्षस शाकिनी डाकिनी अन्तरिक्षग्रह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारण। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं पठते नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं। पञ्चवारं पठे नित्यं सर्वरोगनिवारणं। षड्वारं तु पठे नित्यं सर्वदेववशीकरं। सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकम्। नववारं पठे नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदाम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। कपिश्रेष्ठाय सूराय सुग्रीवप्रियमन्त्रिणे जानकी शोकनाशाय आञ्जनेयाय मङ्गलम्। मनोवेगाय उग्राय कालनेमि विदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम्। महाबलाय शान्ताय दुर्दण्डे बन्धमोचन मैरावणविनाशाय आञ्जनेयाय मङ्गलम्। पर्वतायुधहस्ताय राक्षः कुलविनाशिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम्। विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिः सेवितायास्तु आञ्जनेयाय मङ्गलम्। दीर्घबालाय कालाय लङ्कापुरविदारिणे लङ्किणीदर्पनाशाय आञ्जनेयाय मङ्गलम्। नमस्तेऽस्तु ब्रह्मचारिन् नमस्ते वायुनन्दन नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम्। प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम्। आञ्जनेयाष्टकमिदं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशनम्। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। स्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः। अनुष्टुप् छन्दः। श्रीरामचन्द्रो देवता। सीता इति बीजम्। हनुमानीति शक्तिः। हनुमत्प्रीत्यर्थे पाठे विनियोगः। ध्यानम्। वन्दे वानरनारसिंहखगराट् क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा। हस्ताब्जैरसिकेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरीदहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तरालङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गद लक्ष्मण महाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहित रामचन्द्रवरप्रसादाय षट्प्रयोगागम पञ्चमुखी हनुमन् मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पञ्चमुखी वीरहनुमते स्वाहा। उच्चाटने ॐ ढं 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 कूर्ममूर्तये पञ्चमुखी हनुमते परयन्त्र तन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं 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 हं छं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पञ्चमुखी हनुमते ठं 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 सकलशत्रुसंहारणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पञ्चमुखी वीरहनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पञ्चमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथम ब्रह्माण्डनायकाय पञ्चमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्षग्रह। परयन्त्र परतन्त्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहारणाय पञ्चमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारण। द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं। त्रिवारं पठते नित्यं सर्वसम्पत्करं परं। चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं। पञ्चवारं पठे नित्यं सर्वरोगनिवारणं। षड्वारं तु पठे नित्यं सर्वदेववशीकरं। सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्। अष्टवारं पठे नित्यं सर्वसौभाग्यदायकम्। नववारं पठे नित्यं सर्वैश्वर्यप्रदायकम्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मीफलप्रदम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्। कपिश्रेष्ठाय सूराय सुग्रीवप्रियमन्त्रिणे जानकीशोकनाशाय आञ्जनेयाय मङ्गलम्। मनोवेगाय उग्राय कालनेमि विदारिणे लक्ष्मणप्राणदात्रे च आञ्जनेयाय मङ्गलम्। महाबलाय शान्ताय दुर्दण्डे बन्धमोचन मैरावणविनाशाय आञ्जनेयाय मङ्गलम्। पर्वतायुधहस्ताय राक्षः कुलविनाशिने श्रीरामपादभक्ताय आञ्जनेयाय मङ्गलम्। विरक्ताय सुशीलाय रुद्रमूर्तिस्वरूपिणे ऋषिभिः सेवितायास्तु आञ्जनेयाय मङ्गलम्। दीर्घबालाय कालाय लङ्कापुरविदारिणे लङ्किणीदर्पनाशाय आञ्जनेयाय मङ्गलम्। नमस्तेऽस्तु ब्रह्मचारिन् नमस्ते वायुनन्दन नमस्ते गानलोलाय आञ्जनेयाय मङ्गलम्। प्रभवाय सुरेशाय शुभदाय शुभात्मने वायुपुत्राय धीराय आञ्जनेयाय मङ्गलम्। आञ्जनेयाष्टकमिदं यः पठेत् सततं नरः सिद्ध्यन्ति सर्वकार्याणि सर्वशत्रुविनाशनम्।